17వ దశకం ధ్రువచరిత్రం మోక్షాబ్ధిరాగం. उत्तानपातनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा अन्यासु नीतिरिति पर्तु अनादृता सा त्वमेव नित्यमगति शरणं गतोऽभूत्। अङ्गे पितुः सुरुचिषु पुत्रकम् उत्तमं तं दृष्ट्वा ध्रुव किल सुनीतिसुतोतीरोष्यन् आशिक्षिभे किल शिशुसुधरां सुरुच्याः तुस्सन्ध्यजा खलु भवद्विमुखैरसूया त्वन्मोहिते पितरि पश्यति तारवस्ये दूरं तुरक्ति निगतः निजाम्बां सापि स्वर्गर्मकति सन्द्राणय पुंसां त्वत्पादमेव शरणं शिशवे शशंस आकर्ण्यशोभि भवदर्शन निश्चितात्मा मानी निरेज्य नगरात् किल पञ्चवर्ष सन्दृष्टनारद निवेदितमन्द्रमार्गः त्वामाररात तपसा मनुकाननान्ते ताते विषण्णहृदये नगरीं गतेन श्रीनारदेन परिसान्द्रवित चित्तवृत्तौ बालस्त्वदर्पितमनाः क्रमवर्तितेन निन्ये कठोर तपसा किल पञ्चमासात् तावत्तपोपल निरुच्चवसिते दिगन्ते देवार्तितस्त्वमुदयत् करुणार्द्रचेता त्वत्रूपचित्रसनिलीनमते पुरस्तात् आविर्बभूवित विभो गरुडाधिरूढः त्वद्दर्शनप्रमथभारतरङ्गितं तं त्रिभ्यां निमग्नमिव रूपरसायने ते दुष्टूषमाणम् अवगम्य कपोलदेशे सम्पृष्टवानसि धरणे तथातरेण तावद्विबोधविमलं प्रणुवन्तमेनम् आपाशतास्त्वम् अवगम्य ततीयभावं राज्यं शिरं समनो भूय भुजस्व भूयः सर्वोत्तरं ध्रुवपथं विनिवृत्तिहीनम् इत्युषुक्षि त्वयि गते नृपनन्दनोऽसौ आनन्दिता किल जनो नगरीमुपेतः रेमे शिरं भवदनुग्रहपूर्णकामो ताते गते च वनमादृत राज्यभारः यक्षेण देव निगते पुनरुत्तमेऽस्मिन् यक्षैः सयुक्तनिरतो विरधो मधुक्त्या सान्ध्या प्रसन्त हृदयात् धनधातुभेद तद्भक्तिमेव सुदृढाम् अवृणोत् महात्मा अन्ते भवत्पुरुषनीत विमानयातो मात्रा समं ध्रुवपते मुदितो यमास्ते एवं स्वभृजन बालनलोलतीस्त्वं वातालयातिप निरुन्धि मामयोगात्। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।